नन्दनः पार्थो वत्ससुतिर्भोक्ता दुर्गं गीतामृतं महत् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं जला गान्धारनीलोत्पला राघवती पेणवहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः पाराशर्यवतः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जनषट्पदैरघरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमल प्रध्वंसिन् श्रेयसे दिवाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः यन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः देवाय तस्मै नमः श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता एकादशोऽध्यायः विश्वरूपसन्दर्शनयोगः उवाच परमं गुह्यमध्यात्मसङ्गीतं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम विभूतानां सोमया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतत्तामन्यं महात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपं पुरुषोत्तमा यत्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पार्थरूपाणि शतशोतसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च वसून् रुद्रान् अश्विनो मरुतस्तथा बहुदृष्टपूर्वाणि पश्याश्चर्याणि भारत एकस्तं जगत्कृष्णं चराचरं मम देहे गुणाकेश यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा ददामि ते चक्षुः पश्य मे योगमैश्वरम् उवाच दर्शयामास पार्थाय परमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिव्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा
सा देवं कृताञ्जलिरभाषत। देवांस्तव देवते ब्रह्माण्डमीशं कमलासनस्थं ऋषींश्च सर्वान् नेत्रं पश्यामि त्वं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वं पूर्णेशं समन्ताद्द्वितीयमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यन्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वं हुताशवक्त्रं स्वतेजसा विश्वमिदं वदन्तं द्यावा पृथिव्योरिदं सरण्ये व्याप्तं त्वयैकेन दिशश्च सर्वाः भूतं रूपमुग्रं तमेदं स्वर्गत्रयं प्रव्यथितं महात्मन् केचिद्भीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा सङ्घाः त्वं कलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनो मरुतश्च स्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्ष्यन्ति त्वां स्मिताश्चैव सर्वे रूपं तेर्बहुवक्त्रनेत्रं महाबाहोरुपादं बहुदरं बहुदंष्ट्राकराळं दृष्ट्वा लोका प्रव्यथितास्तरामं नभस्पृशं दीप्तहुतेकवक्त्रं व्याख्यानं दीप्तहुतालनेत्रं दृष्ट्वा त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो मुखानि विश्वानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास धृतराष्ट्रस्य पुत्राः सर्वे विष्णुद्रोणसुतपुत्रस्तदासौ वक्त्राणि ते परमाणा विशन्ति भयानकानि केचिद्विलग्ना दशनान्तरेषु संदृश्यन्ते चूर्णितायुक्तमाङ्गैः यथा नदीनां भवम्बुवेगा समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरान् विशन्ति वक्त्राणि ज्वलन्ति यथा प्रदीपं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि विज्वलन्ति समन्तात् भासस्तवोग्राः प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर विज्ञातुमिच्छामि भवन्तमाद्यं नैव जानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत्प्रवृत्तो लोकाः समाहर्तुमिह प्रवृत्तः हृदे मां न भविष्यन्ति सर्वे एव स्थिता प्रत्यनीकेषु योधाः जित्वा शत्रुं भुङ्क्ष्व राज्यं समृद्धम्
पूर्वमेव निमित्तमात्रम् अवसव्यसाचिन् अन्यानपि योगवीरा जैवाव्यतिष्ठा धृतिः सपत्नान् कृताञ्जलिर्वेपमानः किरीटी जगत् प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति संघाः तन्महात्मन् अनन्तदेवेश जगन्निवास सदसत्तत्परं यत् पुरुषः पुराणः सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते पृष्ठतस्ते सर्व अनन्तदेवे तोऽसि सर्वः मत्वा प्रसभं यदुक्तं हे कृष्ण हे सखेति अजानता महिमानं तवेदं चापहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एको तवाप्यच्युत तत्समक्षं मम प्रमेयं पितासि लोकस्य चराचरस्य कायं सखेव सख्युः यः प्रियायार्हुसितो वसोढुम् त्वं वृषितोऽस्मि दृष्ट्वा प्रवृत्तं मनो मे दर्शय देवरूपा देवेश जगन्निवास चक्रिणं स्तं पृच्छामि त्वं भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच अर्जुनेदं
तप मत्कर्म मत्परमो मद्भक्त संगवर्जिता निर्वैर सर्वभूतेषु यः मामेति पांडव। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे